ओम मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र षड्षष्टितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे अस्माभिः सुसखी अतिसखी इत्यत्र च तत्र घिसंज्ञा न भवति इति नागेशमतं पुरस्कृत्य तत्र प्रतिपादितं। नागेशेन तत्र अतिसखेः आगच्छति इत्यत्र अतिसखे इति प्रयोगे अनिष्टापत्तिः अथवा अपेक्षितानापत्तिः प्रकटिता वर्तते इति कृत्वा सः दीक्षितस्य यः पक्षः नाम अनयोः घिसंज्ञा भवति इति सः पक्षः निराकृतः वर्तते इति किञ्चिदस्माभिः अत्र श्रुतं। यद्यपि मूले तु दीक्षितानुसारं तु अत्र अतिसखी सुसखी इत्यादिशब्दानां तत्र घिसंज्ञा भवत्येव इत्युक्तं। तदनन्तरम् अन्यविधरीत्या अतिसखीशब्दः यः सिद्धः भवति तत्रापि अनङ्नित्वाभावविचारः कृतः। नाम अनङ्नित्व तत्र अनङ् अपि च अणित्वस्य प्रवृत्तिः न भवति इति विचारः कृतः। तदेव तत्र यद्यपि सुसखी अतिसखी इत्यतः परम् इत्यतः अनन्तरम् अस्माभिः परमः सखा यस्य इत्यत्र परमसखः परमसखायो इत्यादीनि अपि रूपाणि साधितानि। तत्र तु अनङ्गणित्वे प्रवर्तेते भाष्ये प्रामाण्यात् इत्यपि अस्माभिः तत्र दृष्टम्। तदनन्तरं प्रकारान्तरेण सिद्ध्यति यः अतिसखीशब्दः तस्य शब्दस्य विषये अपि तत्र अस्माभिः विचारः कृतः। तत्र मूले उक्तं यत् आदौ तु विग्रहः प्रदर्शितः, रूपसिद्धिः दर्शिता, सखीम् अतिक्रान्तः अतिसखिः। तत्र उक्तं लिङ्गविशिष्टपरिभाषायाः अनित्यत्वान्नटच्। अत्र लिङ्गविशिष्टपरिभाषाकारणात् नाम प्रातिपदिकग्रहणे तत्र प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणं भवति इति यत् पूर्वं पठितं। तर्हि सखी इति स्त्रीलिङ्गे विद्यमानान्तादपि तत्र टच् स्यात् इत्युक्तं, परन्तु तथा न भवति, एषा परिभाषा अनित्या अस्ति इति तत्रोक्तं। नाम अस्य अतिसखी गोस्त्रीयोरुपसर्जनस्य इति विधानं कृत्वा तत्र अतिसखी इति शब्दः यः लब्धः भवति अस्मिन् पक्षे अत्र अनङादेशः अणित्वञ्च न भवति। कुतः? तत्र उक्तं गोस्त्रियोः इति ह्रस्वत्वेन सखिशब्दस्य लाक्षणिकत्वात् इति। गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वविधानं कृत्वा यः सखिशब्दः लब्धः वर्तते तस्य लाक्षणिकत्वं भवति। अतः अनङ्नित्वयोः कर्तव्ययोः तत्र तन्नाम अस्माभिः तत्र प्रतिपदोक्तस्य एव ग्रहणं सखिशब्दस्य कर्तव्यं भवति, लाक्षणिकस्य न कर्तव्यं भवति। लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषा नियमितत्वात्। नाम अनया परिभाषया तथा नियमः कृतः वर्तते। अतः प्रकृते तत्र अतिसखिशब्दः न स्वीक्रियते, सखिशब्दः एव तत्र अनगर्थम् अणित्वार्थं च स्वीक्रियते। अपि च सुसखी अतिसखी इत्यत्र पूर्वं तत्र कथम् अनङ् अपि च अणित्करणं च विहितम् इति तत्र तयोः शब्दयोः विशेषस्तु तत्रैव उक्तः। अत्र अतिसखिशब्दः प्रकारान्तरेण साधितः वर्तते। पूर्वं तु अतिशयितः सखा अतिसखा इति साधितम्, अतिसखिशब्दः साधितः, तस्य अतिसखा इत्यादीनि रूपाणि भवन्ति। परन्तु अत्र तु अतिसखी सखीम् अतिक्रान्तः अतिसखी इति हरिवद्रूपाणि भवन्ति इति
विग्रहभेदेन तत्र सखीम् अतिक्रान्तः अतिसखी इत्यत्र लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणमिति परिभाषायाः च उपस्थित्य प्रकृते अनङ् अनङादेशः णिद्वद्भावश्च न भवति इति पठितम्। सम्यक्। न्यायसिद्धा एषा परिभाषा भवति लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणमिति अपि अस्माभिः तत्र पठितम्। अधुना तत्र व्याख्या गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थमासीत्। पङ्क्तिद्वयं पठामि। लाक्षणिकं तु लक्षणानुसन्धानात् विलम्बितोपस्थितिकम् अग्रे उक्तं प्रतिपदोक्तम् आदाय शास्त्रस्य चरितार्थत्वात् लाक्षणिके प्रवृत्तिरिति न्यायसिद्धा चेयं परिभाषा। एषा परिभाषा न्यायसिद्धा वर्तते इत्युक्तम्। तदिदम् अस्माभिः विस्तरेण गतपाठे चर्चितं, गतपाठे विचारितम्। इदानीं सखिशब्दविषये यावान् विशेषः आसीत् सः विशेषः एतावता परिसम्पन्नः भवति। अधुना तत्र पतिशब्दविषये विशेषः अस्ति उच्यमानः। भवतां पुरतः अष्टाध्यायी अस्ति। प्रथमाध्यायस्य चतुर्थपादस्य तत्र पतिस्समास एव इति सूत्रम् अस्त्येव। अष्टमम् इदं सूत्रं भवति। प्रथमाध्यायस्य चतुर्थपादस्य अष्टमं सूत्रं। सम्यक्। पतिशब्दविषये इदानीं विशेषः अग्रे पठनीयः वर्तते। व्याख्याता कथयति पश्यन्तु। एतेन पाठेन एव अस्माकं अजन्तपुल्लिङ्गप्रकरणस्यास्य सप्तषष्टितमस्य पाठस्य अथवा सप्तषष्टस्य पाठस्य आरम्भः भवति। सम्यक्। सूत्रम् एवं वर्तते, पतिस्समास एव इति। सूत्रे पतिः इति प्रथमं पदं वर्तते, प्रथमान्तं च वर्तते। प्रथमाविभक्तेः एकवचनान्तम् इदं वर्तते। समासे इति सप्तम्यन्तं, समासे इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तम् इदं भवति। एव इति अव्ययपदं भवति। समीचीनं। व्याख्याता कथयति पश्यन्तु। शेषोऽघ्यसखी इत्यतः घीत्यनुवर्तते, तस्मात् सूत्रात् घी इत्यस्य अनुवर्तनं भवति। समीचीनं। यद्यपि अत्र पादस्य आरम्भात् आकडारादेका संज्ञा इत्यतः च आरभ्य आकडारादेका संज्ञा विप्रतिषेधे परं कार्यं यूस्त्र्याख्यौ नदी इति एवं रीत्या इत्यतः आरभ्य एतावत् पर्यन्तम् अस्माभिः अन्येषामपि सूत्राणां किञ्चित् परिचयः कृतः। यतः शेषोऽघ्यसखी इत्यत्र शेषपदार्थः कः इति ज्ञानाय ततः प्राक्तनानि सूत्राणि सामान्येन वा ज्ञातव्यानि भवन्ति, तदा तत्र बोधो भवति। तच्च अस्माभिः पूर्वं दृष्टं। भवतु। घी इति प्रकृते अनुवर्तते। कथयति तदाह नाम सूत्रार्थम् आह कथयति। आम्। पतिशब्द इत्यादिना मूले पश्यन्तु। पतिशब्दः समासे एव घिसंज्ञः स्यात्, एवं खलु। समासे शाकल्यलोपद्वारा, शाकल्यमतेन यकारलोपद्वारा तत्र एकारस्य श्रवणं न जायमानं वर्तते। अन्यथा पतिः समासे एव एवं रीत्या अत्र पदच्छेदः अवगन्तव्यः। समीचीनम्। आम्, तर्हि प्रकृते कः अर्थः अवगतः? नाम समासे यदि पतिशब्दः प्रयुज्यते, समासे नाम तदेव तत्र अव्ययीभावः, बहुव्रीहिः, अव्ययीभावः, तत्पुरुषः, बहुव्रीहिः, द्वन्द्वः इत्यादयः ये समासाः, नाम
समस्तपदेषु यदा पतिशब्दः प्रयुज्यते तदा एव तस्य घिसंज्ञायाः च घेर्ङिति आङ्ना स्त्रियाम् इत्यादीनि कार्याणि अस्माभिः पूर्वं पठितानि। अच्छघेः इतोपि तत् घिसंज्ञासम्बद्धानि कार्याणि इतोपि सन्ति, तानि वयम् अग्रिमेषु प्रकरणेषु अनुपदमेव पठिष्यामः। समीचीनम्। तर्हि तत्र कथयति पत्या पत्ये इति एवं खलु। तृतीया विभक्तेः एकवचनम् उपस्थापितं। कुतः इतः एव रूपकथनं, प्रथमा विभक्तिः अथवा द्वितीया विभक्तेः रूपद्वयं कुतः नोक्तम् इति चेत् तत्र हरिवत् रूपाणि, प्रथमा विभक्तौ हरिवत् रूपाणि। कथं? हरिः हरिहरयः इति खलु। तर्हि प्रकृतेपि पतिः पती पतयः इत्येवं रीत्या रूपाणि भवन्ति। सम्यक्। द्वितीयायां विभक्तौ पतिं पती पतीन्। तृतीया विभक्तेः एकवचने तु पतिना इति न भवति। चतुर्थी विभक्तेः एकवचने अपि हरये इतिवत् पतये इति न भवति, पत्ये इति भवति। पत्या पत्ये कथयति घित्वाभावात् नात्वगुणाभावे यणिरूपं, नाम घित्वन्न भवति। अतः घित्वन्न भवति, घित्वस्य अभावः प्रकृते वर्तते। घित्वस्य अभावकारणात् नात्वम् अर्थात् आङ्नास्त्रियाम् इत्यनेन तृतीया विभक्तेः एकवचने टा स्थाने न इति आदेशः न भवति इति। अभावत् नात्व गुणाभावे, अपि च गुणोऽपि न भवति। नात्वस्यापि अभावः भवति, गुणस्यापि अभावः भवति। कदा? घित्वाभावे। नाम चतुर्थी विभक्तेः एकवचने गुणोऽपि न भवति। पते ए तदनन्तरम् अयादेशे च सति पतये इति न भवति इति भावः। पति आ अर्थात् टा इत्यस्य आ अवशिष्यते, यणसन्धिः भवति, पत्या इति सिद्ध्यति। एवमेव तत्र पति ए यण पत्ये तावदेव। एवं खलु। तृतीया विभक्तेः द्विवचने पतिभ्यां, बहुवचने पतिभिः हरिवत् रूपाणि। चतुर्थी विभक्तेः द्विवचने पतिभ्यां, बहुवचने पतिभ्यः हरिवत् रूपाणि। परन्तु तृतीया एकवचने द्विवचने च पतिशब्दस्य घिसंज्ञाभावात् घिसंज्ञाश्रितं कार्यं न भवति इति भावः। समीचीनम्। चतुर्थी सिद्धा पञ्चमी विभक्तेः उपक्रमः। तत्र पञ्चमी विभक्तेः द्विवचने पतिभ्यां, बहुवचने पतिभ्यः हरिवदेव रूपाणि। समीचीनं। तत्र षष्ठी विभक्तेः द्विवचने पत्योः, बहुवचने पतीनां हरिवद् रूपाणि भवन्ति। णत्वं नास्ति तावदेव बहुवचने, अन्यत् सर्वं समानं। विमर्शः कर्तव्यः अस्ति पञ्चमी विभक्तेः एकवचने, षष्ठी विभक्तेः च एकवचने। सम्यक्। तत्र मूले पश्यन्तु, पत्युः रूपद्वयं दत्तं। कोऽभिप्रायः रूपद्वयस्य लेखनस्य? अर्थात् पञ्चमी विभक्तेः एकवचने अपि पत्युः इत्येव रूपं, षष्ठी विभक्तेः एकवचने अपि पत्युः इत्येव रूपं भवति इति भावः। सम्यक्। आम्। तर्हि तत्र अग्रे उच्यते ख्यत्यातित्युक्तम्। एवं खलु। ख्यत्यात् परस्य पूर्वं सूत्रं पठितं खलु अस्माभिः। किखि तिथि इत्यनयोः कृतयणादेशयोः यः अकारः तस्य उकारः भवति सख्युः इति रूपसाधनवेलायां। तर्हि प्रकृते अपि उभयत्रापि अस् इति अवशिष्यते। पति अस्, पति अस्, ङसि
ङस् इत्यनयोः अस् इत्येव अवशिष्यते, यण् भवति। घिसंज्ञा नास्ति इति कृत्वा यण् भवति। पत्यस् पत्यस् इति उभयत्रापि आगच्छति। तत्र ख्यत्यात् परस्य खि इत्यस्य उदाहरणं पूर्वं दृष्टं, ति इत्यस्य अधुना दृश्यमानं वर्तते, एवं खलु। तत्रापि खि इति दीर्घः यः उक्तः, ति इति दीर्घः उक्तः, तस्य उदाहरणानि यत्र उपस्थितानि भविष्यन्ति तत्रैव द्रक्ष्यामः। भवतु। तर्हि उत्वं जातम्, उभयत्रापि अकारस्य स्थाने उकारः, पत्युस् पत्युस् इति रूपद्वयं लब्धं। ततः सकारस्य ऋत्वविसर्गद्वारा पत्युः इति रूपम् उभयत्रापि लभ्यते इति पञ्चमी विभक्तिः षष्ठी विभक्तिः च सिद्धा भवति। क्रमः वर्तते सप्तम्याः। तत्र कथयति पत्यौ शेषं हरिवत् मूले। तत्र पत्यौ इति सप्तमी विभक्तिः एकवचने, पतिशब्दात् ङि इति प्रत्ययः भवति खलु। तत्र सख्यौ इत्यत्र पठितां व्यवस्थां स्मारयन् अस्ति कः व्याख्याता, पश्यन्तु। घित्वाभावात् अच्चघेः इत्यभावे घिसंज्ञा न भवति इति कृत्वा अच्चघेः इति न प्रवर्तते, अन्यथा पतौ इति भवति स्म। यतः अच्चघेः इत्यनेन ङि इत्यस्य स्थाने औदादेशः, इकारान्तस्य च अकारः इति आदेशः क्रियते, अन्त्यस्य इकारस्य स्थाने अकारः भवति, हर औ हरौ इति यथा तथा। परन्तु पतिशब्दस्य तु घिसंज्ञा न भवति, समासे एव घिसंज्ञा भवति। अत्र तु समासः नास्ति, पतिशब्दस्तु असमासावस्था वर्तते। सम्यक् कथयति घित्वाभावात् अच्चघेः इत्यभावे, नाम अच्चघेः इत्यस्य सूत्रस्य अभावे, औत् इति ङेरौत्वे, नाम ङि इत्यस्य स्थाने औत्वं भवति, केन औत् इति इत्यनेन सूत्रेण। तच्च सूत्रं पूर्वमस्माभिः पठितं। यणि रूपम्, औत्वे सति यणि, अत्र इदं रूपं लभ्यते इति भावः। सम्यक्। अतः पति औ इकारः यः वर्तते तस्य यणादेशविधानेन यकारः लभ्यते, पत् य औ पत्यौ इति रूपं सिद्धं भवति। समीचीनम्। ततः अग्रे कथयति आरम्भसामर्थ्यादेव नियमार्थत्वे सिद्धे। एवम् अग्रे कश्चन अन्यः विचारः, परन्तु इदानीं मूले किं कथयति पश्यन्तु। शेषं हरिवत्, नाम तत्र सप्तमी द्विवचने हर्योः इतिवत् पत्योः, बहुवचने हरिषु इतिवत् पतिषु इति रूपम्। अन्यत्र अन्यत्र च अस्माभिः तानि तानि रूपाणि दृष्टानि एव। समीचीनम्। ततः अग्रे कथयति, व्याख्याता विशेषं कथयन्नस्ति, तत् पश्यामः। कथयति आरम्भसामर्थ्यादेव नियमार्थत्वे सिद्धे, नाम आरम्भसामर्थ्यादेव अत्र नियमः भवितुमर्हति स्म खलु। नाम पतिः समासे तावदेव इत्यतावदेव सूत्रं कर्तुं शक्यते खलु। का पत्तिः वा न वा? तर्हि पतिः समासे एतावदेव सूत्रं यदि आरभ्यते, कथयति सिद्धे, नाम एतावति सूत्रे सत्येव तत्र पतिशब्दः समासे एव घिसंज्ञां लभते, असमासे तु घिसंज्ञां न लभते इति विषयस्य स्पष्टता भवति खलु। कथयति सिद्धे एवकारस्तु पतिरेव समासे घिरिति, नाम पतिशब्दः एव यः अस्ति सः एव समासे घिसंज्ञां प्राप्नोति इति विपरीतनियमव्यावृत्त्यर्थः इति। नाम एवकारः एतादृशस्य विपरीतनियमस्य निवृत्त्यर्थं। कः विपरीतनियमः स्यात् यदि एवकारः न स्यात्? पतिः एव समासे घिः, नाम पतिशब्दः एव समासे घिसंज्ञां प्राप्नुयात्, अन्ये केऽपि शब्दाः घिसंज्ञां न प्राप्नुयुः इति एतादृशविपरीतनियमस्य निवृत्त्यर्थम्।
अन्यथा समासे अन्येपि अपेक्षिताः केचन शब्दाः येषां समासे अपि घिसंज्ञा अपेक्षिता तेषामपि घिसंज्ञा न स्यात्। एवं खलु सुसखी इत्यादीनि दृष्टानि खलु पूर्वं, तत्रापि समासः एव अस्ति खलु, परन्तु तत्र घिसंज्ञाश्रितानि कार्याणि कृतानि वा न वा? तर्हि प्रकृते अपि एवकाराभावे नाम एवकारग्रहणाभावे पतिशब्दः यः वर्तते सः एव समासे घिसंज्ञकः भवति स्म। अन्येषां तु समासे सर्वात्मना घिसंज्ञायाः निषेधः एव भवति स्म। अतः सः निषेधः यथा न स्यात् तदर्थं तत्र अस्माभिः एवकारस्य ग्रहणं सूत्रे कर्तव्यम् अथवा तस्य ग्रहणस्य प्रयोजनम् अवगन्तव्यम् इति भावः। समीचीनम्। ततः अग्रे कथयति समासे तु भूपतये इति। समासे तु घिसंज्ञा भवत्येव इति भावः। तत्र भुवः पतिः भूपतिः एवं षष्ठीतत्पुरुषसमासः अत्र अस्माभिः अवगन्तव्यः। समीचीनम्। तत्र इदानीं समासे अयं पतिशब्दः लब्धः वर्तते इति कृत्वा अस्य घिसंज्ञा भवति। यतः पतिः समासे एव इति नियमः कृतः वर्तते। घिसंज्ञा अस्ति चेत् घिसंज्ञाश्रितं कार्यमपि अत्र भवत्येव। घिसंज्ञाश्रितं कार्यं किमिति चेत् तदेव भूपति ङे इत्यवस्थायां घेर्ङिति इत्यनेन भूपति इत्यत्र इकारस्य गुणः। भूपते ए गुणः एकारः भवति। भूपते ए इत्यवस्थायां भूपते इत्यत्र यः एकारः तस्य अयादेशः भवति। भूपतय ए भूपतये इति रूपं तत्र सिद्धं भवति। समीचीनम्। ततः अग्रे भूपतिना इत्याद्युपलक्षणं नाम भूपतये इत्यादि इति एकः प्रयोगः यः दत्तः सः भूपतिना इत्यादीनां रूपाणां भूपतिना वा भूपतौ वा इत्यादीनां रूपाणाम् अपि ज्ञापकं भवति। नाम तानि अपि रूपाणि अत्र घिसंज्ञापक्षे हरिवत् साधनीयानि इति भावः। तर्हि भूपति इति शब्दः इति शब्दे समासे पतिशब्दः वर्तते इति कृत्वा हरिवत् रूपाणि भूपतिशब्दस्य भवन्ति। एवमेव पृथ्वीपतिः चन्द्रपतिः तारापतिः इत्यादीनां सर्वेषामपि रूपाणि तत्र ज्ञेयानि। सम्यक्। अग्रे कथयति सीतायाः पतये नमः इत्यादि तु आर्षम् इति कथयति। तत्र प्रायः रामरक्षास्तोत्रं भवति वा इति स्मरामि। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः सीतायाः पतये नमः इत्युच्यते। तत्र वस्तुतः पतये इति प्रयोगः न सिद्ध्यति। एवं किल तस्य प्रयोगस्य सिद्धिरेव न भवेत्। कुतः? यतोहि पतिशब्दस्य तु समासे एव घिसंज्ञा भवति। समासातिरिक्तस्थले तु घिसंज्ञा न भवति। समासातिरिक्तस्थले घिसंज्ञाश्रितं कार्यं यदि न स्यात् तर्हि तु तत्र घेर्ङिति इत्यनेन गुणः अपि न स्यात्। यथा अस्माभिः उपरि रूपं साधितं पत्ये तदेव स्यात्। तथापि कथं कविना पतये इति परियुक्तम् कथयति इति त्वार्षं नाम आर्षत्वात् तस्य साधुत्वं मन्यते। नाम केनचन शिष्टेन प्रयुक्तं वर्तते। शिष्टेन कृतः प्रयोगः एषः वर्तते इति कृत्वा शिष्टप्रयोगसामर्थ्यात् इदं तत्र साधुत्वकोटौ चिन्त्यते। यद्यपि वयं तु अस्य प्रयोगस्य करणे न समर्थाः एतादृशप्रयोगस्य करणे। यतोहि एषा परिपाटी वस्तुतः नास्ति।
तादृशाः केचन प्रयोगाः दृश्यन्ते, यत्र व्याकरणविरोधः दृश्यते, वाङ्मयगतभाषा परम्पराविरोधः दृश्यते, भाषा प्रयोगपरम्पराविरोधः दृश्यते। परन्तु तादृशाः प्रयोगाः शिष्टेन यदि प्रयुक्ताः तर्हि ते प्रयोगाः तत्र साधुत्वात् अङ्गीक्रियन्ते, आर्षत्वात् तेषां साधुत्वम् अङ्गीक्रियते इति वक्तव्यम्। अस्तु, तर्हि पतिशब्दविषये एतावानेव विशेषः अत्र आसीत्, स च विशेषः सम्पन्नः। अधुना वयं जानीमः, वयं सर्वादौ अकारान्तपुल्लिङ्गशब्दानां विषये पठितवन्तः, तदनन्तरम् आकारान्तपुल्लिङ्गस्य विषये पठितवन्तः, इकारान्तपुल्लिङ्गशब्दानां विषये वयं पठन्तः स्मः। तत्र अधुना ह्रस्व इकारान्तशब्दानां क्रमे अग्रे कतिशब्दः वर्तते, कतिशब्दविषये तत्र उच्यमानं वर्तते। तत्र कथयति, व्याख्यातारं पश्यामः। अथ कतिशब्दे विशेषं दर्शयति इति कथयति। कतिशब्दः नित्यबहुवचनान्त इति मूले पश्यन्तु। कतिशब्दः नित्यं बहुवचनान्तः, एवं खलु। अस्य शब्दस्य तत्र एकवचनं न भवति, द्विवचनम् अपि न भवति, बहुवचनं भवति। बहुवचनान्तमेव इदं शब्दस्वरूपम् अथवा अयं शब्दः प्रयुज्यते, बहुवचनान्ततयैव। कथयति अग्रे, किमस्सङ्ख्यापरिमाणे इति एकं सूत्रं वर्तते। किमस्सङ्ख्यापरिमाणे डति च इत्यनेन किं शब्दात्, नाम किम् इति शब्दः यः वर्तते तस्मात् शब्दात् बहुत्वसङ्ख्यावच्छिन्नसङ्ख्येयविषयप्रश्नः, विषयप्रश्ने एव डतिः इति। नित्यबहुवचनान्तः कुतः? तत्र प्रामाण्यं यच्छन्नस्ति, महाभाष्यस्य प्रामाण्यं। किं शब्दात् नाम तत्र किमसङ्ख्यापरिमाणे डति च इत्यनेन सूत्रेण किम् इत्यस्मात् शब्दात् डति प्रत्ययः विधीयते, तस्य अति अवशिष्यते। टेः इत्यनेन किम् इत्यत्र विद्यमानस्य इम् इत्यस्य लोपः भवति, किम् इति तत्र टिभागः भवति, अतः क इत्येव अवशिष्यते। क अति कति कति इति रूपं सिद्धं भवति। तत्र तद्विषये एव कथयन्नस्ति, नाम किमस्सङ्ख्यापरिमाणे इत्यनेन किं शब्दात् बहुत्वसङ्ख्यावच्छिन्नसङ्ख्येयविषयप्रश्ने, नाम बहुत्वसङ्ख्यावच्छिन्नः यः सङ्ख्येयः वर्तते, एवं खलु, तद् सङ्ख्येयविषयः यः वर्तते, तत् सङ्ख्येयविषयप्रश्नः यः वर्तते, तत् प्रश्नार्थं खलु प्रयुज्यते अयं कति इति शब्दः। विषयप्रश्ने एव डतिप्रत्ययः भवति इत्यर्थः। सम्यक्। तर्हि तत्र नाम अस्य सरलतया इदमेव अवगच्छन्तु, डतिप्रत्ययः किं शब्दात् बहुवचने एव भवति इति भाष्ये स्पष्टत्वात् इति भावः। भाष्ये अयं विषयः स्फुटतया स्पष्टतया उक्तः वर्तते। अतः तं विषयं पुरस्कृत्य वयं तत्र वक्तुं शक्नुमः यत् कति इति शब्दः नित्यं बहुवचनान्तः भवति इति। एवं खलु। तर्हि पश्यन्तु, अत्र अस्माभिः कतिशब्दस्य नित्यबहुवचनान्तानि रूपाणि सम्यक् त्रिषु लिङ्गेषु अपि समानतया भवन्ति यानि, तानि कानि कानि साधनीयानि वर्तन्ते इति चेत् कति प्रथमा विभक्तिः, कति द्वितीया विभक्तिः, समीचीनं। तत्र कतिभिः तृतीया विभक्तिः, चतुर्थी विभक्ति कतिभ्यः, पंचमी कतिभ्यः, षष्ठी कतीनां, सप्तमी कतिषु, एवं रीत्या नित्यबहुवचनान्ते बहुवचने एव अस्य शब्दस्य प्रयोगाः अस्माभिः साधनीयाः तत्र वर्तन्ते। अतः तत्र कति इति बहुवचने त्रिषु अपि लिङ्गेषु अयं कतिशब्दः समानतया भवति इति अयमपि विषयः अस्माभिः अग्रे श्रोष्यते। नाम वचनत्रये अपि यथा युष्मच्छब्दः अस्मच्छब्दः इत्यनयोः तत्र
समानानि एव रूपाणि त्रिषु अपि लिङ्गेषु भवन्ति। तद्वत् कतिशब्दस्यापि त्रिषु लिङ्गेषु समानानि रूपाणि भवन्ति, तत्र भेदः एव नास्ति। तर्हि तत्र अस्माभिः कतिशब्दस्य प्रथमाविभक्तेः द्विवचने, कतिशब्दस्य क्षन्तव्यः, कतिशब्दस्य प्रथमायां विभक्तौ, कतिशब्दस्य द्वितीयायां च विभक्तौ, उभयत्र कति कति इति रूपद्वयं साधनीयं वर्तते। तत्र प्रथमायां विभक्तौ जस् प्रत्ययः, द्वितीयायां च विभक्तौ शस् प्रत्ययः यः भवति, तस्य षड्भ्यो लुक् इत्यनेन सूत्रेण अग्रे गत्वा लुक् कर्तव्यः करिष्यते, परन्तु तदर्थं षट् संज्ञा का भवति इति आदौ अस्माभिः ज्ञातव्यं वर्तते। तदर्थं षट् संज्ञाविधानम् इदानीम् आदौ उच्यते। सम्यक् कथयति। अथ षट् संज्ञाकार्यं वक्ष्यन्, नाम अग्रे षड्भ्यो लुक् इत्यनेन षट् संज्ञाकार्यं वक्ष्यते, ग्रन्थकारः वदिष्यति। सम्यक्। षट् संज्ञोपयोगिनीं संख्यासंज्ञामाह, नाम षट्संज्ञोपयोगिनां षट्संज्ञायाः कृते उपयोगिनी या वर्तते संख्यासंज्ञा, तां संख्यासंज्ञाम् आह, नाम कथयति। सूत्रं वर्तते। नाम षट्संज्ञा ज्ञातव्या चेत् संख्यासंज्ञा अपेक्षिता। यतः तत्र संख्या काश्चन तत्र नाम यस्य षट्संज्ञा वक्ष्यते डति च इत्यनेन, डत्यन्ताः संख्याः षट्संज्ञाः स्यात्, डत्यन्ता संख्या षट्संज्ञा स्यात् इति वक्ष्यते। तत्र डत्यन्तस्य संख्यासंज्ञा अपि भवति इति आदौ उच्यमानं वर्तते। सम्यक्। एतेन संख्या संज्ञा केषां भवति इत्यपि स्पष्टम् अस्माकं ज्ञातं भविष्यति। सम्यक्। अतः किं पठन्तः स्मः, कथं परस्परं सम्बन्धः पठ्यमानानां सूत्राणाम् अथवा पठ्यमानेषु सूत्रेषु वर्तते इत्यपि वयं बुद्धौ तत्र स्थापयेम। समीचीनं। तर्हि तत्र कथयति, अथ षट्संज्ञाकार्यं वक्ष्यन् षट्संज्ञोपयोगिनीं संख्यासंज्ञामाह, नाम संख्यासंज्ञाम् आदौ कथयन् अस्ति। सूत्रं वर्तते बहुगणवतुरतिसंख्या इति। सूत्रे द्वे पदे स्तः बहुगणवतुडति इति प्रथमाविभक्तेः एकवचनान्तम् अत्र इदं पदं भवति। संख्या इत्यपि प्रथमाविभक्तेः एकवचनान्तं पदं भवति। सम्यक्। व्याख्याता कथयति, बहुश्च गणश्च वतुश्च डतिश्च इति समाहारद्वन्द्वः, प्रकृते समाहारद्वन्द्वः वर्तते। अत एव प्रथमाविभक्तिः सत्यम्, अत एव एकवचनं नपुंसकलिङ्गं च प्रकृते श्रूयमाणं वर्तते इति भावः। सम्यक्। तर्हि बहुगणवतु डति, द्वितीयं पदं संख्या इत्युक्तमेव। अग्रे कथयति, एतत् संख्यासंज्ञं स्यादित्यर्थः। एवं खलु। नाम एतत् किं, बहुगणवतु डति इति एतत् यद् वर्तते तत्। समीचीनं। कथयति, फलितमाः एते इति, नाम एते संख्यासंज्ञाः स्युः। मूले उक्तं खलु। एते नाम के, बह्वादय इत्यर्थः। नाम बहु गण वतु, वतु इत्यनेन प्रत्ययः उच्यते, तद् वक्ष्यते अग्रे। डति इति प्रत्ययः अपि वर्तते। अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः। अतः वतु प्रत्ययान्ताः शब्दाः, डति प्रत्ययान्ताश्च ये शब्दाः वर्तन्ते, तेषां शब्दानां संख्या इति संज्ञा भवति इति भावः। समीचीनं। कथयति, बह्वादय इत्यर्थः उक्तं। तदनन्तरम् अग्रे पश्यन्तु, बहुगणशब्दौ इह त्रित्वादिपरार्धान्तसंख्याव्यापकधर्मविशेषवाचिनौ गृह्येते। बहुशब्दात् अपि च गणशब्दात्
प्रकृते त्रित्वादिपरार्धान्तसङ्ख्याव्यापकधर्मविशेषवाचिनम् एतौ अर्थात् त्रित्वं त्रयः ये भवन्ति अथवा तत्र तृतीया या सङ्ख्या वर्तते ततः आरभ्य परार्धसङ्ख्यां यावत्यः सङ्ख्या वर्तन्ते त्रित्वादिपरार्धान्तसङ्ख्याव्यापकधर्मविशेषवाचिनौ नाम तदेव तावत्पर्यन्तं या सङ्ख्या वर्तते तावत्पर्यन्तम् एतेषां कश्चन धर्मः विशिष्टः धर्मः यः विशेषः वर्तते तावत्पर्यन्तम् एतौ शब्दौ व्यापकौ वर्तेते त्रित्वपरार्धान्तसङ्ख्याव्यापकधर्मविशेषवाचिनौ परार्धान्तं यावत् सङ्ख्यायाः तत्र व्यापकत्वं वर्तते तादृशव्यापकधर्मविशेषवाचकौ एतौ शब्दौ वर्तेते इतोपि सरलतया अत्र यदि कथनीयं तर्हि त्रिशब्दः क्षन्तव्यः बहुशब्दः गणशब्दश्च त्रि इति सङ्ख्यातः आरभ्य परार्ध इति अन्तिमा या सङ्ख्या वर्तते तावतीं सङ्ख्यां यावदपि ग्रहणं करोति सहस्रं लक्षं कोटिः अर्बुदं खर्वम् इत्यादीनां सर्वेषामपि तत्र बहु इति शब्देन गण इति शब्देन च अवगमनम् अथवा ग्रहणम् अथवा तस्मिन् अर्थे एतत् सङ्ख्याद्वयं प्रयोक्तुं शक्यते त्रयः ये सन्ति तेषां कृते अपि चत्वारः सन्ति पञ्च सन्ति तेषां कृते अपि बहुशब्दस्य गणशब्दस्य च सङ्ख्याशब्दस्य प्रयोगः भवितुम् अर्हति अर्थात् बहुशब्दाख्यस्य सङ्ख्याशब्दस्य गणशब्दाख्यस्य च सङ्ख्याशब्दस्य प्रयोगः तत्र त्रि इति सङ्ख्यातः आरभ्य परार्धसङ्ख्यां यावदपि कर्तुं वयं शक्नुमः कथयति न तु वैपुल्यसङ्घवाचिनौ नाम बहुशब्दः गणशब्दश्च प्रकृते नाम अस्मिन् सूत्रे वैपुल्यवाचकः नास्ति एवं खलु वैपुल्य नाम विपुलता महत्ता दीर्घता अत्यधिकता एवं खलु अपि च सङ्घवाचिनौ गणशब्दः सङ्घवाचकः अपि प्रयुज्यते सङ्घो नाम समूहः वानवः तत्र बहुशब्दः वैपुल्यवाचकोऽपि प्रयुज्यते गणशब्दः सङ्घवाचकः अर्थात् समूहवाचकः अपि प्रयुज्यते परन्तु तयोः क्रमशः वैपुल्यसङ्घवाचकयोः शब्दयोः बहु गण इत्यनयोः प्रकृते ग्रहणं नास्ति प्रकृते तु तत्र द्वित्वादिपरार्धान्तसङ्ख्याव्यापकधर्मविशेषवाचिनौ एव एतौ बहुगणशब्दौ अवगन्तव्यौ इति विशेषः अत्र उच्यमानः वर्तते कुतः कथयति सङ्ख्यायते अनया इति अन्वर्थसंज्ञा विज्ञानः नाम प्रकृते बहुशब्दः गणशब्दश्च क्रमशः तत्र वैपुल्यवाचकः वा अथवा तत्र सङ्घवाचकः वा कुतः न स्वीकर्तव्यः तत्र किं प्रामाण्यम् इति चेत् तत्र उच्यते नाम प्रकृते सङ्ख्या इति संज्ञा विधीयते सङ्ख्यासंज्ञा अन्वर्थसंज्ञा वर्तते सङ्ख्यायते अनया नाम यया गणना क्रियते यत् सङ्ख्यावाचकशब्देन विशेषेण गणना क्रियते नाम सङ्ख्येयस्य गणना क्रियते सङ्ख्येयार्थः ज्ञायते सा सङ्ख्या वर्तते अतः तादृशसङ्ख्यायनं तु अथवा तादृशसङ्ख्यानं तु अथवा गणना तु विपुलवाचकः यः बहुशब्दः वर्तते अथवा सङ्घवाचकः यः गणशब्दः वर्तते तेन शब्देन न सम्भवति इति तत्र सङ्ख्या इति शब्दस्य अन्वर्थसंज्ञात्वं वर्तते यतः सर्वनामसंज्ञा अन्वर्थसंज्ञा वर्तते अन्वर्थसंज्ञात्वं वर्तते इति कृत्वा तत्र बहु अपि च गणशब्दौ बहु अपि च गण इति एतौ द्वौ शब्दौ वैपुल्यसङ्घवाचिनौ स्वीकर्तुं नैव शक्येते इति भावः समीचीनम्
अग्रे कथयति। बहुगणशब्दयोः विषये विशेषम् उक्तवान् व्याख्याता। इदानीं डतुवती इत्यनयोः विषये कथयति। डतुवती प्रत्ययौ। डतुवती इत्येतौ प्रत्ययौ क्षन्तव्यः। डतुवती इति न वतुडति। वतु अर्थात् वतुप्, डतिः अर्थात् तदेव कश्चन प्रत्ययविशेषः अथवा प्रत्ययः, यस्य विषये वयम् अचिरेण पठिष्यामः। तत्र किमसङ्ख्यापरिमाणे डति इति इत्यनेन सूत्रेण यस्य अस्माभिः स्मरणं कृतं प्रत्ययस्य, सः प्रत्ययः प्रकृतसूत्रे डति इति शब्देन गृहीतः वर्तते। वतु इत्यत्र च वतुप्रत्ययः गृहीतः वर्तते। कथयति अग्रे। संज्ञाविधौ इहापि तदन्तग्रहणं, नाम प्रकृते संज्ञाविधौ वर्तते। का संज्ञा वर्तते? संख्यासंज्ञा वर्तते। अतः संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणम्, एवं खलु। प्रकृते प्रत्ययग्रहणे तदन्तग्रहणम् इति वर्तते इति भावः। कुतः? अस्माभिः तत्र अयं विचारः पूर्वं कृतः खलु। डतरडतम इत्यनयोः प्रत्यययोः ग्रहणसमये अयं विचारः कृतः वर्तते। तर्हि प्रकृते स्मारयति। कुतः? नाम कुतः वधुवन्तस्य अथवा डत्यन्तस्य एव अत्र ग्रहणं कर्तव्यं। वत्वन्तस्य डत्यन्तस्य एव अत्र ग्रहणं कुतः? तस्य नाम वत्वन्तस्य डत्यन्तस्य एव तत्र संख्यासंज्ञा इति कुतः उच्यते? वतु अपि च डति इत्यनयोः केवलयोः प्रत्यययोः अपि संख्यासंज्ञा कुतो नोच्यते चेत् तत्र उच्यते केवलयोः प्रयोगानर्हतत्वात्। नाम केवलौ एतौ यौ वर्तेते तयोः द्वयोः प्रयोगः न सम्भवति इति। अनयोः प्रयोग अनर्हत्वं वर्तते इति। अनयोः अयं नाम केवलयोः द्वयोः स्वातन्त्र्येण प्रयोगः न भवति। एतदन्तयोः एव अथवा एतदन्तानां शब्दानामेव प्रयोगः भवति इति भावः। साक्षात् डतरडतम् इत्यत्र यथा विचारः कृतः तद्वदेव अत्रापि इति भावः। कथयति अग्रे। वतुरिह यत्तदेतेभ्यः परिमाणे वतुपिति तद्धितप्रत्ययो गृह्यते। एवं खलु। अयञ्च इदञ्च सूत्रम् अस्माभिः तद्धितेषु पठिष्यते। तद्धितप्रकरणे पठिष्यते। कथयति यत्तदेतेभ्यः परिमाणे वतुपिति तद्धितप्रत्ययः गृह्यते। कथयति न तु तेन तुल्यं क्रिया चेद्वतिः। यतः वतुप् इत्यस्यापि वत् इति अवशिष्यते, वति इत्यस्यापि वत् इति अवशिष्यते। एकं सूत्रं वर्तते तेन तुल्यं क्रिया चेद्वतिः। तद्धितेषु एव इदमपि सूत्रम् अस्माभिः पठिष्यते। कथयति तेन तुल्यं क्रिया चेद्वतिः इति वतिरपि न गृह्यते। सम्यक्। कुतः? अग्रे कथयति उकारानुबन्धात्। नाम सूत्रे उकारानुबन्धग्रहणं कृतं वर्तते। एवं खलु। सानुबन्धकनिरनुबन्धकयोः सानुबन्धकस्यैव ग्रहणम् इति प्रायः न्यायोऽपि वर्तते, परिभाषापि वर्तते, पठिष्यते अग्रे। अस्तु। तर्हि प्रकृते अनुबन्धसहितं नाम उकारानुबन्धसहितः पठितः वर्तते सूत्रे। तर्हि उकारानुबन्धसहितस्य एव प्रत्ययस्य अत्र ग्रहणं भविष्यति। उकारानुबन्धसहितः यः प्रत्ययः नास्ति वति इति, स तु इकारानुबन्धसहितः वर्तते इति कृत्वा यद्यपि उभयोः वति इत्येव अवशिष्यते, अङ्गीकुर्मः। तथापि वति इत्यस्य अत्र ग्रहणं न भवति। सम्यक्। कथयति अग्रे। डतिरपि किमस्सङ्ख्यापरिमाणे डति च इति विहितः तद्धित एव गृह्यते। वतुना साहचर्या नाम वतुप्रत्ययः तद्धितप्रत्ययः वर्तते। अतः डतिप्रत्ययः अपि किमस्सङ्ख्यापरिमाणे डति च इत्यनेन सूत्रेण यः तद्धित संज्ञात्वेन विहितः यः डतिप्रत्ययः नाम तद्धितेषु पठितः डतिप्रत्ययः एव अत्र किमसङ्ख्यापरिमाणे डति च इत्यनेन विहितः डतिप्रत्ययः एव अत्र गृह्यते। कुतः? वतुना साहचर्यात्। नाम वतुप्रत्ययः तत्र तद्धितप्रत्ययः पठितः वर्तते इति कृत्वा। तर्हि कः न ग्राह्यः? कथयति न तु भातेर्डवतु इति विहितः कृदपि। भातेर्डवतु इत्यस्यापि तत्र
नाम भातेर्डवतुः इति विहितः कृदपि नाम तस्य ग्रहणं तु अत्र न कर्तव्यम् इति भावः। परन्तु भातेर्डवतुः इत्यत्र कथयन् अस्ति खलु, डवतुः इत्यत्र तु प्रयोगः साध्यते अस्माभिः भवतु, तत्र भातेर्डवतु नाम भा धातोः डवतु प्रत्ययः क्रियते, भा डवतु, डवतु इत्यस्य अवतु इति अवशिष्यते। डित्वसामर्थ्यात् भा इत्यत्र आकारलोपः भवति, भ अवतु भवतु इति शब्दः सिद्धः भवति। अत्रापि यः उकारः वर्तते तस्यापि संज्ञा भवति, भवत् इति अवशिष्यते। तर्हि डथिना सह अस्य तुलना न युज्यते, अहं चिन्तयामि इदं न युज्यते व्याख्यातुः। यदि उभयोः अनुबन्ध लोपादिकं विधाय समानं रूपं यदि अवशिष्टं भवति स्म तदा शङ्का कर्तुं शक्यते स्म। आम्, यद् भातेर्डवतुः इत्यनेन विहितः डवतुः अत्र न गृह्यते, परन्तु न खलु एवं सम्भवति, यतोहि डति इति तु यः प्रत्ययः तस्य तु अति इति अवशिष्यते, अतः एव कति इत्यत्र अति इति श्रवणं भवति। डवतुः इत्यस्य तु अवतु इति अवशिष्यते, तुलनैव नास्ति। आम्, पूर्वं तु अस्माभिः तेन तुल्यं क्रिया चेत् वतिः इति वतिः, यत्तदेतेभ्यः परिमाणे वतु इत्यत्र वतु इत्यनयोः या तुलना कृता, या आपत्तिश्च दर्शिता, सा तु युज्यते। यतः वतुपः अपि वत् अवशिष्यते, वतिः इति प्रत्ययस्यापि वत् इत्येव अवशिष्यते। अत्र तथा नास्ति, डति इत्यस्य अति इति अवशिष्यते, डवतु इत्यस्य तु अवतु इति अवशिष्यते, तत्रापि उकारः अपि न तिष्ठति, अवत् इत्येव अवशिष्यते। अतः भवत् इति शब्दः वस्तुतः लभ्यते सर्वनामगणे यः पठितः वर्तते, वा न वा? तथा चेत् प्रकृते एषा तुलना न युज्यते इति मम भाति। कश्चन अत्र सङ्गतेः प्रकारः भवद्भिः यदि दृश्येत तर्हि भवन्तः निश्चयेन मां बोधयन्ति श्रोतारः सुधीयः इति प्रार्थये। भवतु। अग्रे कथयति, नाम एतत् सूत्रसम्बद्धः एव कश्चन विचारः उच्यमानः वर्तते। ननु सङ्ख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच इत्यादि सङ्ख्याप्रदेशेषु बह्वादीनामेव चतुर्णां ग्रहणं स्यात्। तत्र यद्यपि द्विस्त्रिश्चतुरिति कृत्वोऽर्थे इत्यादि सूत्रपठनवेलायां सन्धिप्रकरणे वयं सङ्ख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुचिति सूत्रविषये पठितवन्तः, भवन्तः स्मरेयुः। यद्यपि इदं सूत्रं तु तद्धितेष्वेव पठिष्यते इत्यप्युक्तं, परन्तु सूत्रमिदं पूर्वम् आगतं, नाम सन्धिप्रकरणे द्विस्त्रिश्चतुरिति कृत्वोऽर्थे इति सूत्रपठनवेलायाम् अस्य सूत्रस्य चर्चा तत्र जाता। समीचीनं। तर्हि तत्र कथयति, सङ्ख्यायाः क्रियाभ्यावृत्तिगणने इत्यादि सङ्ख्याप्रदेशेषु, नाम इत्यादि सङ्ख्याप्रदेशेषु तत्र सङ्ख्याशब्दः आगतः अस्ति। सङ्ख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच, तस्य उदाहरणानि कथं भवन्ति? कृत्वसुचः कृत्वस् इति अवशिष्यते, पञ्चकृत्वः, षट्कृत्वः, सप्तकृत्वः, पुनः कृत्वसुचर्थे सुचप्रत्ययोपि विधीयते, द्विः, त्रिः, चतुः इत्यादीनि रूपाणि अपि तत्र सम्भवन्ति। एवं खलु? तर्हि किं कथयन् अस्ति चेत्, नाम तत्र सङ्ख्याग्रहणं कृतं खलु, सङ्ख्यासंज्ञा केषां भवति? बहुगणवतु डति। तत्र बहुशब्दस्य, गणशब्दस्य, वतुप्रत्ययान्तस्य, डतिप्रत्ययान्तस्य एव सङ्ख्यासंज्ञा भवति इत्युच्यते। तर्हि कृत्वसुचप्रत्ययः यः वर्तते सः तु सङ्ख्यावाचकात् शब्दात् खलु विहितः। केन सूत्रेण? सङ्ख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच। अतएव पञ्चकृत्वः, षट्कृत्वः, द्विः, त्रिः, चतुः इत्यादीनि रूपाणि सिद्ध्यन्ति। कुतः? यतः तत्र द्वि, त्रि, चतुर्
पञ्चन् षट् षष् सप्तन् अष्टन् इत्यादयः सङ्ख्याशब्दाः प्रयुज्यन्ते, परन्तु तानि न स्युः रूपाणि इति आक्षिप्यते पूर्वपक्षिणा। पञ्चकृत्वः, षट्कृत्वः, सप्तकृत्वः इत्येवम्, अथवा द्विः त्रिः चतुः इत्येवं रीत्या रूपाणि न स्युः इति। कुतो न स्युः इति चेत् तत्र संख्या नाम केषां बहुगणवतुडति एतेषामेव। तर्हि बहुशब्दादेव कृतुसुच् स्यात् बहुकृत्वः, गणशब्दादेव कृतुसुच् स्यात् गणकृत्वः, वतुप्रत्ययान्तादेव कृतुसुच् स्यात्, डतिप्रत्ययान्तादेव कृतुसुच् स्यात् कतिकृत्वः। द्वि त्रि चतुर् पञ्च षट् सप्तन् पञ्चन् षट् सप्तन् इत्यादि या सङ्ख्याः शब्दाः श्रूयन्ते तेभ्यस्तु कृतुसुच न स्यात् इति अस्याः पङ्क्तेः अभिप्रायः। कुतः? यतोहि 1 2 3 4 5 6 7 8 इत्यादीनां सङ्ख्याशब्दानां सङ्ख्यासंज्ञा सूत्रकारेण नोक्ता, वा न वा? सः तु सङ्ख्यासंज्ञां केषां कथयन् अस्ति? बहु गण वतुप्रत्ययान्तः डतिप्रत्ययान्तश्च एतेषामेव सङ्ख्या संज्ञां सूत्रकारः कथयन् अस्ति। एवं किल? एवं चेत् तर्हि तु भोः कथं पञ्चकृत्वः द्विः त्रिः वा इत्यादीनि रूपाणि स्युः? तदेव अत्र आक्षेपः आरब्धः वर्तते। स एव आक्षेपः आरब्धः वर्तते। पश्यन्तु, पुनः पठन्तु। नानु सङ्ख्यायाः क्रियाभ्यः वृत्तिगणने कृतुसुच् इत्यादिसङ्ख्याप्रदेशेषु बह्वादीनाम् एव चतुर्णां ग्रहणं स्यात्। आदिशब्देन अन्यत्रापि यत्र सङ्ख्याशब्दः सूत्रेषु आगतः तत्र सर्वत्र एतेषामेव चतुर्णां ग्रहणं स्यात् कथयति। न तु लोकप्रसिद्धसङ्ख्यावाचकानामपि लोके सङ्ख्याशब्दाः नाम के? 1 2 3 4 5 6 7 8 इत्यादयः एव खलु व्यवह्रियन्ते लोके, 1 2 3 4 इत्यादि रूपेण। लोकं पृच्छति चेत् आम् बहुगणवतु डति एतेषां किं नाम भवति, कोऽपि सङ्ख्या इति नाम भवति इति कोऽपि न वदिष्यति। सम्यक् खलु? तर्हि परन्तु सङ्ख्यायाः क्रियाभ्यः वृत्तिगणने कृतुसुच् इत्यत्र तु सङ्ख्यावाचकादेव खलु तत्र विधीयते कृतुसुच् प्रत्ययः, वा न वा? बहुशब्दादपि विधीयते, परन्तु सङ्ख्यावाचकेभ्यः अपि, नाम लोके व्यवह्रियमाणाः याः सङ्ख्याः सन्ति ताभ्योऽपि खलु व्यवह्रियते सङ्ख्या इति शब्दः। तर्हि कथयति, तत्र कारणमपि कथयति, कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययः इति न्यायात्। व्याकरणे कृत्रिमाकृत्रिमयोः कृत्रिमे एव कार्यसम्प्रत्ययः भवति, मुख्यकार्यसम्प्रत्ययः भवति इत्यपि अस्माभिः पूर्वं श्रुतं। परन्तु कृत्रिमाकृत्रिमयोः कृत्रिमे कार्यसम्प्रत्ययः नाम कार्यस्य विधानं, कार्यस्य प्रवृत्तिः कृत्रिमे एव भवति, अकृत्रिमेन भवति। कृत्रिमं नाम यत् कृतं वर्तते पाणिनिना, किं बहुगणवतु डतिसङ्ख्या नाम बहुगणवतु एतेषां चतुर्णामेव डतिसङ्ख्या क्षन्तव्यः, बहुगणवतु डति एतेषां चतुर्णामेव सङ्ख्याशब्दः उक्तः वर्तते, अतः एषा सङ्ख्याशब्दः कृत्रिमा वर्तते। 1 2 3 इत्यादीनां तु सङ्ख्याशब्दः नोक्ता, सा तु लोके व्यवह्रियमाणा वर्तते। स्वाभाव्येन लोके सङ्ख्यात्वेन व्यवह्रियमाणाः इमाः सङ्ख्याः वर्तन्ते इति कृत्वा एषा अकृत्रिमा, न च सूत्रेण एतेषां सङ्ख्या कृता वर्तते। अतः तत्र कश्चन न्यायः, यद्यपि अग्रे पठिष्यते अयं न्यायः, आगमिष्यति, परिभाषा अस्ति एषा। कृत्रिमाकृत्रिमयोः कृत्रिमे एव कार्यस्य सम्प्रत्ययः भवति इति पूर्वपक्षी कथयन् अस्ति।
कथयति अग्रे ततश्च पञ्चकृत्व इत्यादि न स्यात् इति चेत् न। तदेव पूर्वपक्षी कथयति एवं चेत् पञ्चकृत्वः तत्र चतुःकृत्वः षट्कृत्वः सप्तकृत्वः इत्यादयः प्रयोगाः एव न स्युः न स्यात् इति चेत् न तथा न शङ्कनीयं भोः। अत्र भवता श्रोतव्यं ज्ञातव्यम् इतोपि सिद्धान्ताः ज्ञेयाः यद्यपि सत्यं भवता स्वज्ञानपरिधेः अनुसारं पूर्वपक्षः उत्तमः एव स्थापितः परन्तु अत्र अस्ति कश्चन विशेषः सः विशेषः श्रूयताम् इति कथयति। किं कथयति सङ्ख्याया अतिशन्तायाः कन् इत्यतः समाधानम् आरभ्यते। एतावता पूर्वपक्षः आक्षेपः यः आसीत् सः बुद्धौ स्थापनीयः। इतः समाधानम् अस्ति। किं कथयति सङ्ख्याया अतिशन्तायाः कन् इत्यत्र तिषदन्तपरिदासबलेन सङ्ख्याप्रदेशेषु कृत्रिमाकृत्रिमन्याया प्रवृत्तिज्ञापनात् न हि विंशतिशब्दादिशब्दानां कृत्रिमा सङ्ख्यासंज्ञा अस्ति न चैवं सति बहुगणो अस्तु अग्रे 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 आरप्स्यते। अत्र एषा या पङ्क्तिः वर्तते कुतः इतः आरभ्य सङ्ख्याया अजन्तायाः कन् इत्यत्र तिषदन्तपरिदासबलेन सङ्ख्याप्रदेशेषु कृत्रिमाकृत्रिमन्याया प्रवृत्तिज्ञापनात् इति एषा पङ्क्तिः अवगन्तव्या चेत् सङ्ख्याया अतिशदन्तायाः कन् इत्यस्य सूत्रस्य सूत्रार्थः सामान्येन अस्माभिः ज्ञेयः। सूत्रेण उच्यते सङ्ख्यायाः पञ्चम्यन्तं पदम् अस्ति तत्र अतिशदन्तायाः इत्यपि पञ्चम्यन्तं वर्तते। अतिशदन्तायाः इति पदं सङ्ख्यायाः इति पदस्य विशेषणं भवति। पदद्वयमपि पञ्चम्यन्तं वर्तते। कन् इति विधीयमानं प्रथमान्तं वर्तते। सङ्ख्यायाः कन् प्रत्ययः भवति इति सूत्रार्थः। परन्तु कीदृश्याः सङ्ख्यायाः कन् प्रत्ययः भवति इति चेत् तत्र अतिशदन्ता या सङ्ख्या वर्तते तस्याः सङ्ख्यायाः अथवा तत्सङ्ख्यावाचकात् शब्दात् कन् प्रत्ययः भवति। इदानीम् अतिशदन्ता सङ्ख्या नाम का तज्ज्ञातव्यम्। अत्रैव सर्वं रहस्यं वर्तते। अत्रैव समाधानम् अस्ति। तिश्च शच्च अस्य विग्रहं वदन्नस्मि अतिशदन्ता इति शब्दस्य। तिश्च शत् च तिशतौ अन्ते यस्याः सा तिषदन्ता। समीचीनम् अवगतम्। तिः च शत् च तिषतौ अन्ते यस्याः सा तिषदन्ता। समीचीनं न तिषदन्ता अतिषदन्ता न तत्पुरुषसमासः यथा न अश्वः यथा न ब्राह्मणः अब्राह्मणः एवं खलु अथवा न खरः अखरः इति वत् न अतिषदन्ता न तिषदन्ता अतिषदन्ता। समीचीनं तस्याः अतिषदन्तायाः इत्युच्यते। अर्थात् कस्य विशेषणमिदं कस्य शब्दस्य कस्य पदस्य इति चेत् सङ्ख्यायाः इति पदस्य विशेषणमिदम्। अर्थात् तादृशसङ्ख्यावाचकात् शब्दात् कन् इति प्रत्ययः भवति आर्हीयेषु अर्थेषु तद्धितेषु पठ्यते इदं सूत्रं ठञधिकारे तत्र आर्हीयप्रकरणे इदं पठ्यते। नाम तादृशसङ्ख्यावाचकात् शब्दात् कन् प्रत्ययः भवतु यस्याः सङ्ख्यायाः अन्ते ति इति न स्यात् यथा 20 24 25 इत्यादि। अपि च शत् इत्यपि न स्यात् यथा 30 40 50 शत् अस्ति सर्वत्र अन्ते। तादृश्याः सङ्ख्यायाः कन् प्रत्ययः भवति। अतः तत्र तादृशी सङ्ख्या स्वीक्रियते यथा पञ्चन् तस्मात् कन् प्रत्ययः भवति। नकारलोपः पञ्चकः इति रूपं सिद्ध्यति। सम्यक्। आम् प्रकृते समाधानं कथं तद्वयम्
अग्रिमे पाठे चिन्तयिष्यामः। अद्य तावत् भवन्तः सङ्ख्यायादिदन्तायाः कन् इति सूत्रस्य अर्थं सम्यक् बुद्धौ स्थापयन्तु, उदाहरणं बुद्धौ स्थापयन्तु, पूर्वपक्षश्च यः अत्र वर्तते तं पूर्वपक्षं बुद्धौ स्थापयन्तु। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे सप्तषष्ठः पाठः अथवा सप्तषष्टितमः पाठः सम्पन्नतां गतः। ओम् नमः सर्वेभ्यः श्रोतृभ्यः।